वीरः हनूमान् वानरसेनाप्रस्थानम्। सीतावार्तां श्रुतवतः रामस्य हृदयं नितरां सन्तप्तम् अस्ति। एतत्क्षणे एव कथमपि सीतायाः पुरतः स्थातव्यम् इति इच्छति तदीयं हृदयम्। भयङ्करीणां राक्षसीनां मध्ये स्थितां सीता कल्पनमात्रेण अपि द्रष्टुं न इच्छति सः। सीता यद्यत् उक्तवती तत् सर्वं पुनः पुनः हनुमतः मुखात् श्रुतवान् अस्ति रामः, तथापि न तृप्तिः तस्य। आञ्जनेय, सीतया अन्यत् किमपि यदि उक्तं स्यात् तर्हि तत् स्मृत्वा वदतु कृपया इति पुनरपि उक्तवान् रामः। आर्य, काकवृत्तान्तं मां निवेद्य सीता उक्तवती यत् एषः वृत्तान्तः निवेदितः चेत् मद्दर्शनं भवता कृतम् इत्यत्र रामः विश्वसति एव इति। तया एतदपि उक्तम्। येन रामेण दर्भम् अभिमन्त्रयता महती शक्तिः सृष्टा, तेन कुतो वा एते क्षुल्लकाः राक्षसाः न मार्यन्ते। यदि रामः इच्छेत् तर्हि राक्षसानां मारणं क्षणमात्रस्य कार्यम्। रामेण लक्ष्मणः वा कुतो न प्रेषितः, अथवा विधेः एव एषः दोषः। अहं कुत्र अस्मि इति तौ न जानीतः। एवं स्थिते किं वा कुरुतः तौ। इदानीं तु भवता अहं दृष्टा। इतः परम् अविलम्बेन मम इतः मोक्षः स्यात् खलु। मया पूर्वजन्मनि महत् पापम् आचरितम् आसीत् इति भाति। अतः एतादृशं कष्टम् अनुभूयते। आस्तां तावत् मां कुत्रापि अपश्यतोः तयोः कियत् दुःखं स्यात्, तयोः सान्त्वनं करोतु भवान् इति। सगद्गदम् एतत् सर्वम् उक्त्वा भवान् एव शरणं मम इति वदन्ती चूडामणिं मम हस्ते निक्षिप्य अभिज्ञानार्थम् एतदपि ददातु इति उक्तवती सा। सर्वेषां कुशलं पृष्टवती सा। सुग्रीवबलेन सह आगत्य अचिरात् एव रामलक्ष्मणौ राक्षसान् रावणं च संहृत्य भवतीं बन्धविमुक्तां कुरुतः इति मया तस्याः सान्त्वनं कृतम्। अतः अविलम्बेन तस्याः बन्धविमोचनोपायः चिन्तनीयः इति निवेदितवान् हनुमान्। हनुमतः वचनस्य श्रवणतः रामस्य दुःखं शान्तम्, सन्तोषः उद्गतः। सः सुग्रीवलक्ष्मणादीन् पश्यन् एतेन हनुमता महत् कार्यं कृतम्, अनन्यासाध्यं कार्यम् एतत्। समुद्रलङ्घनार्थं वायोः गरुडाच्च ऋते हनुमान् एकः एव समर्थः। मायाबलेन आवृतां लङ्कां विनायासं प्रविश्य अग्निना तां पुरीं दग्ध्वा भयं जनयित्वा सकुशलं प्रत्यागमनं किम् अल्पं कार्यम्। सुग्रीवस्य आज्ञायाः पालनसमये हनुमान् स्वबुद्धिमत्ताम् अपि उपयुज्य अशोकवनध्वंसं, राक्षसवधं, लङ्कापुरीदाहं च कुर्वन् राक्षसपक्षे महतीं भीतिम् उत्पाद्य एव प्रत्यागतवान्। एतेन कृत्येन सुग्रीवस्य सन्तोषं वर्धितवान् अस्ति। रघुकुलस्य अपि साहाय्यं कृतं तेन। एवं महत्कार्यं कृतवन्तं हनूमन्तं वनवासी अहं सत्कर्तुं न शक्नोमि किल इत्येव दुःखं मम। सीतान्वेषणं कृतवतः, तद्द्वारा मम प्राणान् रक्षितवतः एतस्य प्रत्युपकारं केन वा क्रमेण करोमि। हनूमन्, दातुं तु किमपि नास्ति मम समीपे, आलिङ्गनमात्रं ददामि भवते इति उक्त्वा हनूमन्तं दृढम् आलिङ्गितवान्। हनूमान् आनन्दाश्रूणि स्रावयन्, एतत्तु दिव्यसुखम्। भवतः पादसेवकत्वं मम सदा यथा स्यात् तथा अनुगृह्णातु कृपया इति उक्त्वा रामं साष्टाङ्गं नमस्कृतवान्। असाध्यं साधयतः भवतः विनयः अपि अपूर्वः एव इति उक्तवान् रामः। अनन्तरं क्षणकालम् आलोच्य रामः
पुनः उक्तवान्, इतः परम् अविलम्बेन अग्रिमं पदं चिन्तनीयम्। लङ्का जेतव्या चेत् वानरैः समुद्रलङ्घनं कृत्वा लङ्कासमीपं गन्तव्यम्। किन्तु अपारस्य समुद्रस्य लङ्घनं कथम्? सङ्कल्पमात्रेण अल्पेन वा प्रयत्नेन एतत् न साध्यति खलु। अतः समुद्रलङ्घनोपायः कः इदानीम् इति। तदा सुग्रीवः रामम् उक्तवान्, एतदर्थं किमर्थं तावती चिन्ता? सीतादेवी कुत्र अस्ति इति, शत्रुः कीदृशः इति च ज्ञातम् अस्ति। अतः लङ्कासमीपं कथमपि गमिष्यामः एव वयम्। समुद्रः अत्र विघ्नकारः न भवेत्। वयं सेतुं निर्माय समुद्रं लङ्घयिष्यामः। अस्माकं पक्षे पराक्रमशालिनः बहवः सन्ति। अतः सेतुनिर्माणं न कष्टाय। यदि सेतुनिर्माणं न शक्येत तर्हि मार्गान्तरं चिन्तयिष्यामः वयम्। समुद्रलङ्घनं तु कथमपि करिष्यामः एव। एतस्मिन् सन्दर्भे भवतः चिन्ता अनुचिता। मार्गचिन्तने भवान् अपि सहकरोतु। रावणसंहारः निश्चयेन भविष्यति। अन्तिमजयः अस्माकम् एव। सद्यः समुद्रतीरं गच्छामः वयम्। तीरे प्राप्ते कोऽपि नूतनः उपायः स्फुरेत् अपि वृथा चिन्तनार्थं न एषः समयः। अग्रे सरामः वयम् इति। तदा रामः हनूमन्तं पश्यन् उक्तवान्, सेतुं निर्माय तपसा मार्गान्तरं प्राप्य शोषयित्वा वा वयं समुद्रलङ्घनं कर्तुं शक्नुमः। अनन्तरकार्यम् अपि इदानीम् एव चिन्तयामः चेत् वरं खलु। अतः लङ्का कीदृशी इति वदतु तावत्। तत्र कति दुर्गाणि सन्ति? तत्रस्य सैन्यस्य परिमाणं कियत्? कतिविधाः रक्षणोपायाः आश्रिताः तत्र? प्राकारः तत्रत्यः कीदृशः? सर्वं विस्तरेण वदतु तावत् इति। लङ्का सुविशाला नगरी। तत्र असङ्ख्याः राक्षसाः सुखेन जीवन्ति। समग्रे नगरे अश्वाः, रथाः, गजाः च तत्र तत्र दृश्यन्ते। समग्रस्य नगरस्य 4 महाद्वाराणि सन्ति। तानि च नितरां दृढानि। द्वाराणां पार्श्वे एव बाणवर्षणं शिलापातनं च कर्तुं समर्थानि यन्त्राणि सन्ति। यदि कोऽपि शत्रुः द्वारसमीपे आगच्छेत् तर्हि एतानि यन्त्राणि एव तं नाशयिष्यन्ति। अतः लङ्काप्रवेशः सर्वथा असाध्यः। एतावदेव न, द्वारस्य पार्श्वे घोराः आयुधधारिणः राक्षसाः सदा रक्षणकार्यरताः भवन्ति। तेषां हस्ते स्थितं परिघाध्यायुधं युगपत् एव 100 जनान् मारयितुं समर्थम्। नगरीं परितः सुवर्णप्राकारः अस्ति। प्राकारं परितः गभीराः परिखाः सन्ति। तासु घोराः मकराः, तिमिङ्गलाः, दंष्ट्रायुक्ताः मीनाः च सन्ति। परिखायाः क्रमणार्थं प्रतिद्वारसमीपं काष्ठानिर्मिता सेतुः भवति। तस्याः स्थापनार्थम् अपनयनार्थं च यन्त्रस्य उपयोगः क्रियते। युद्धप्रसङ्गे असति अपि रावणः सेनां व्यवस्थिततयैव स्थापयति। अन्यच्च सा च नगरी त्रिकूटपर्वतस्य उपरि अस्ति। अतः शत्रुः कोऽपि कुतश्चित् आगतः चेदपि रक्षकभटैः ज्ञायते एव। एवं सर्वथा दुर्भेद्या दुर्ज्ञेया च अस्ति लङ्का। तत्र किं प्रचलति इति वार्तां बहव्यः कोऽपि ज्ञातुं न शक्नोति। नगर्याः द्वाराणां समीपे लक्षशः आयुधधारिणः राक्षसाः भवन्ति। मध्यभागे अपि असङ्ख्याः राक्षसभटाः भवन्ति। एवं स्थिते अपि मया तत्र उत्पातः उत्पादितः। परिखाक्रमणार्थं स्थापिताः काष्ठसेतवः मया भञ्जिताः। बहवः राक्षसाः सेनाप्रमुखाः च मारिताः।
अग्निदाहेन महती हानिः नगरे उत्पादिता। अतः लङ्कायाः शक्तिः किञ्चिदिव क्षीणा। तेषु महती भीतिः उत्पन्ना अपि। यदि अङ्गदः, द्विविदः, जाम्बवान्, मैन्दः, नीलः, गवयः, अहं च गच्छेम, तर्हि लङ्कां निश्चयेन जेष्यामः। समुद्रक्रमणम् अपि समस्यायै न भवेत्। अतः अचिरात् एव मुहूर्तनिश्चयः वरम् इति उक्तवान् हनूमान्। एतत् सर्वं श्रुत्वा रामः सुग्रीवम् उक्तवान्, सर्वं भवता अपि श्रुतं खलु? इदानीम् एव प्रस्थानं करवाम वयम्। एषः अभिजिन्मुहूर्तः सर्वकार्यार्थसाधकः इति। सुग्रीवेण प्रस्थानम् अङ्गीकृतम्। तदा रामः प्रयाणविषये एवम् उक्तवान्। सेनानायकः नीलः अग्रणीः सन् सेनाः फलसमृद्धियुक्तेन मार्गेण नयतु। अस्माकं गमनं ज्ञात्वा शत्रवः विघ्नम् उत्पादयेयुः। अतः केनचन अग्रे गत्वा मार्गम् उभयतः परीक्ष्य मार्गस्य निष्कण्टकतां दृढीकुर्वन्तु। प्लवनसमर्थाः केचन आकाशमार्गेण गच्छन्तः अग्रिमं मार्गं निश्चिन्वन्तु। येषां सामर्थ्यं न्यूनं ते अत्रैव तिष्ठन्तु। कष्टसहने ये समर्थाः, युद्धे च ये निपुणाः, ते केवलम् इतः प्रस्थानं कुर्वन्तु। केचन सेनायाः आन्तरिकव्यवस्थाभारं निर्वहन्तु इति। रामस्य निर्देशस्य अनुगुणं वानरसेना तस्मिन् एव क्षणे ततः प्रस्थिता। महाकायः गजः, बलशाली गवयः, शूराग्रणीः गवाक्षः च सेनायाः अग्रभागे स्थितवन्तः। प्लवने विशेषसामर्थ्यवान् वृषभः सेनायाः दक्षिणपार्श्वस्य रक्षणार्थं नियुक्तः। गन्धमादनः वामपार्श्वस्य रक्षकः अभवत्। रामं स्कन्धे उपवेश्य हनूमान् सेनायाः मध्ये गच्छति स्म। लक्ष्मणं स्वस्कन्धे उपवेश्य अङ्गदः हनूमन्तम् अनुसृतवान्। जयकारः घोषध्वनिः च अधिकतया न कृतः। सैन्यं दक्षिणाभिमुखं प्रस्थितम्। वानराः प्लवमानाः कूर्दन्तः भयरहिते विशालप्रदेशे सिंहनादं कुर्वन्तः च अग्रे गच्छन्ति स्म। मार्गे यत् कन्दमूलफलादिकं लभ्यते तदेव तेषाम् आहारः। महासमुद्रसदृशी वानरसेना पर्वतान्, नदीः, अरण्यानि च अतिक्रम्य अग्रे गच्छन्ती अस्ति। मार्गे अल्पा अपि विपत् न उपस्थिता। बन्धुगृहं गच्छत्सु यथा उत्साहः भवति तथा उत्साहः आसीत् युद्धार्थं प्रस्थितेषु वानरेषु अपि। अल्पेन एव कालेन महेन्द्रपर्वतः सम्प्राप्तः। रामः पर्वतशिखरम् आरुह्य समुद्रं दृष्टवान्। सुग्रीवः लक्ष्मणः चापि तेन सह आस्ताम्। शिखरात् अधः आगत्य सेनायाः पार्श्वे स्थित्वा सुग्रीवम् उक्तवान् रामः, इदानीम् अस्माभिः अत्रैव वसतिः कल्पनीया। समुद्रलङ्घनार्थं कः उपायः इति चिन्तनीयम्। चिन्तनार्थं कालः अपेक्षितः एव। अतः तावत्कालं सेना विश्रान्तिसुखम् अनुभवतु। किन्तु केनापि समूहं परित्यज्य दूरे न गन्तव्यम्। सर्वासु दिक्षु प्रबला रक्षणव्यवस्था भवतु। गूढचराणां दृष्टिः सर्वत्र भवतु इति। सुग्रीवः प्रमुखान् आहूय करणीयानि कार्याणि आदिश्य तान् प्रेषितवान्। त्रिषु स्थलेषु सेनानिवेशः उपकल्पितः। समुद्रस्य अपारतां, महतां तरङ्गाणां निरन्तरतां, तदा तदा दृष्टिपथम् आगच्छतां समुद्रवासिनां जलचराणां क्रूरतां, समुद्रस्य अगाधतां च दृष्ट्वा वानराः परस्परं वदन्ति स्म, एतस्य समुद्रस्य क्रमणार्थं कीदृशः मार्गः चिन्त्येत? सेतुनिर्माणादिकम् अत्र सम्भाव्येत किम्?
यदि न तर्हि कः अन्यः मार्गः इति। अत्र लङ्कायाम् अपि चिन्ताक्रान्तता। हनूमता रावणः सर्वथा पराजितः आसीत्। शत्रुबलेन दृष्टिपातं कर्तुम् अपि यत्र न शक्यते तादृशम् अभेद्यं दुर्गं कपिः एषः एकाकितया प्रविश्य सीताम् अन्विष्टवान् आसीत्। चैत्रप्रासादादीन् भञ्जितवान् आसीत्। बहून् राक्षसयोद्धान् मारितवान् आसीत्। सभाम् अपि निर्भयं प्रविश्य अप्रियवचनानि सधैर्यम् उक्त्वा अन्ते समग्रां लङ्कायाम् अग्निं योजितवान् आसीत्। एतत् सर्वं रावणस्य हृदयं दहति स्म। सः सभाम् आयोज्य इदानीम् अस्माभिः किं करणीयम्? कः उपायः आश्रितः चेत् अस्माकं जयः हितं च साध्येत् इति पृष्टवान्। रामः महत्या सेनया सह लङ्काम् उद्दिश्य आगच्छन् अस्ति इति वार्ता रावणेन ज्ञाता आसीत्। कपिसेना केनापि उपायेन समुद्रलङ्घनं करिष्यति एव इति सः जानाति स्म। एवं स्थिते शत्रुसम्मुखीकरणं कथम्? प्रजानां, सेनायाः, नगर्याः च रक्षणं कथम् इति सभायां पृष्टवान् रावणः। तदा उत्साहिनः केचन राक्षसाः उक्तवन्तः, प्रभो, अस्माकं महती सेना अस्ति। अपूर्वाणि आयुधानि अस्मत्समीपे सन्ति। अप्रतिमवीराः अपि अत्र सन्ति। अतः कापि चिन्ता करणीया नास्ति। शिवस्य आत्मीयः कुबेरः अपि भवता वशीकृतः। देवेन्द्रः अपि भवतः आज्ञां शिरसा पालयति। त्रिषु लोकेषु भवतः नाम श्रुत्वा भीतिम् अप्राप्नुवन् कोऽपि नास्ति। सर्वे राजानः भवतः मन्दहासम् अनुग्रहं भावयन्ति। एवं स्थिते का कथा रामस्य? वानरसेनायाः नाशनार्थम् इन्द्रजित् एकः एव अलम्। अतः प्रभो, कापि चिन्ता करणीया नास्ति इति। अत्रान्तरे प्रहस्तः उत्थाय, प्रभो, भवतः पुरतः स्थातुं देव दानव गन्धर्वादयः अपि न शक्नुवन्ति। वयं यदा किञ्चित् अजागरूकाः आस्म तदा सः वानरः हनूमान् आगत्य कपिचेष्टां प्रदर्श्य अधावत्। भवतः दयया एव सः सजीवं गतः। यदि भवता तस्य मरणम् आज्ञापितं स्यात् तर्हि सः एतावता नामावशिष्टः अभविष्यत्। भवान् इदानीम् आज्ञां करोतु। अहं समग्रे प्रपञ्चे स्थितान् वानरान् समूलं नाशयित्वा जगत् वानररहितं करिष्यामि इति उक्तवान्। दुर्मुखः नाम राक्षसः उत्थाय, वानराणाम् उन्मूलनाय अहम् एकः एव अलम् इति उक्तवान्। वज्रदंष्ट्रः नाम अन्यः, अहं गत्वा न केवलं वानरान्, रामलक्ष्मणसुग्रीवान् अपि संहृत्य आगमिष्यामि इति उक्तवान्। मम हस्ते स्थितं परिघायुधम् एकम् एव कपिकुलनाशनाय अलम् इति अन्यः उक्तवान्। एवं यदा एकैकः वदति तदा अन्ये राक्षसाः वानरान् उपहसन्तः अट्टहासं कुर्वन्ति स्म। वज्रदंष्ट्रः अन्यम् अपि उपायं सूचितवान्। कामरूपिणः राक्षसाः मानवरूपं प्राप्य सहस्राधिकसंख्यया रामसमीपं गच्छेयुः। वयं भरतेन प्रेषिताः, भरतः सेनया सह आगच्छन् अस्ति इति ते वदेयुः। तावता लङ्कातः निर्गता लङ्कासेना आकाशात् शिलाकण्टकादीनि पातयित्वा वानरसेनां नाशयेत्। एतत् सर्वं दृष्ट्वा दुःखवेगवशात् सुग्रीवः, रामः, लक्ष्मणः इत्यादयः हृदयस्तम्भनं प्राप्य प्राणैः वियुक्ताः भविष्यन्ति इति। तदा निकुम्भः उत्थाय उक्तवान्, एतावान् परिश्रमः किमर्थम्? अहम् एकः एव गत्वा रामं, लक्ष्मणं, वानरप्रमुखं च संहृत्य आगमिष्यामि। तदा युद्धकथा दूरीकृता भविष्यामि इति। यदि अनुज्ञा स्यात्
तर्हि सर्वान् वानरान् खादित्वा लङ्कायां निश्चिन्तवातावरणं परिकल्पयिष्यामि इति वज्रहनुः नाम राक्षसः उक्तवान्। एवं राक्षसाः आयुधम् उन्नीय स्वसामर्थ्यख्यापेन एव मग्नाः आसन्। सर्वे रावणस्य प्रीतिसम्पादने निरताः, किन्तु कोऽपि कालोचितसूचनादानेन समर्थः न आसीत्। अनुवर्तते।